श्रीमद्भागवतम् इरण्डावद् स्कन्धम् ऐन्दावद् अध्यायम्। अथ पञ्चमोऽध्यायः। नारद उवाच। देवदेव नमस्तेऽस्तु भूतभावनपूर्वज। तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम्। यद्रूपं यदधिष्ठानं यतः सृष्टमिदं प्रभो। यत्संस्थं यत्परं यच्च तत्तत्त्वं वद तत्त्वतः। सर्वं ह्येतद् भवान् वेदभूतभव्यभवत्प्रभुः। करामलकवद्विश्वं विज्ञानवसितं तव। यद्विज्ञानो यदाधारो यत्परस्वं यदात्मकः। एकसृजसि भूतानि भूतैरेवात्ममायया। आत्मन्भावयसे तानि न पराभावयन् स्वयम्। आत्मशक्तिमवष्टभ्य मूर्धनाभिरिवाक्लमः। नाहं वेद परं ह्यस्मिन् नापरं न समं विभो। नामरूपगुणैर्भाव्यं सदसत्किञ्चिदन्यतः। स भवानचरद्घोरं यत्तपस्सु समाहितः। तेन कैदयसे न स्वं पराशङ्कां प्रयच्छसि। एतन्मे पृच्छतः सर्वं सर्वज्ञ सकलेश्वर। विजानीहि यतैवेदमहं बुद्धयेऽनुशासितः। ब्रह्मोवाच। सम्यक् कारुणिकस्येतं वत्सते विचिकित्सितं। यदहं चोदितः सौम्य भगवद्वीर्यदर्शने। नानृतं तव तच्चापि यथा मां प्रब्रवीषि भोः। अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे। येन स्वरोषिषा विश्वं रोचितं रोचयाम्यहं। यथार्कोऽग्निर्यथा सोमो यदर्क्षग्रहतारकाः। तस्मै नमो भगवते वासुदेवाय धीमहि। यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुम्। विलज्जमानया यस्य स्थातुमीक्षापते मुया। विमोहिता विगतन्ते ममाहमिति दुर्धियः। द्रव्यं कर्म च कालश्च स्वभावो जीव एव च। वासुदेवात् परो ब्रह्मण्य चान्योऽर्थोऽस्ति तत्त्वतः। नारायणपरा वेदा देवा नारायणाङ्गजाः। नारायणपरा लोका नारायणपरामकाः। नारायणपरो योगो नारायणपरं तपः। नारायणपरं ज्ञानं नारायणपरा गतिः। तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः। सृज्यं सृजामि सृष्टोऽहमीक्षयैवाभिचोदितः। सत्त्वं रजस्तम इति निर्गुणस्य गुणस्त्रयः। स्थितिसर्गनिरोधेषु गृहीता मायया विभोः। कार्यकारणकर्तृत्वे द्रव्यज्ञानक्रियाश्रयाः। बध्नन्ति नित्यदा मुक्तं मायिनं पुरुषं गुणाः। स एष भगवान् लिङ्गे श्रीभिरेभिरथोक्षजः। स्वलक्षितगतिर्ब्रह्मन् सर्वेषां ममशेश्वरः। कालं कर्म स्वभावं च मायशो मायया स्वया। आत्मन्यतृचया प्राप्तं विबुभूषुरुपादते। कालात् गुणव्यतिकरपरिणामस्वभावतः। कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत्। महतस्तु विकुर्वाणात् रजसत्वो बभ्रुमहिदात्। तमप्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः। सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधाः। वैकारिकस्तैजसश्च तामसश्चेति यद्विधा। द्रव्यशक्तिक्रियाशक्तिर्ज्ञानशक्तिरिति प्रभो। तामसादभिभूतादेर्विघुर्वाणदभून्नभः। तस्य मात्रा गुणशब्दो लिङ्गं यद्द्रष्टृदृश्ययोः।
नभसोत विकुर्वाणधभूत् स्पर्शगुणोन्निलः परान्वयात् शब्दवांश प्राणवोजस्सहो बलम् वायोरपि विकुर्वाणत् कालकर्मस्वभावतः उदपद्यते तेजो वै रूपवस्पर्शशब्दवत् तेजसस्तु विकुर्वाणादसीतम्बोरसात्मकं रूपवत्स्पर्शवच्चाम्बो घोषवच्च परान्वयात् विशेषस्तु विर्गुणवानदम्बशोगगन्धवनभूत् परान्वयात् रसस्पर्शाब्दरूपगुणान्वितः वैकारिकान्मनो जज्ञे देवा वैकारिका दश दिग्वादाकब्रचेदोष्वीवह्नीन्द्रोपेन्द्रमित्रकाः तैजसा तु विकुर्वाणीन्द्रियाणि दशाभवन् ज्ञानशक्तिक्रियाशक्तिर्बुद्धिप्राणश्च तैजसौ श्रोत्रं त्वग्घ्राणातृग्जिह्वा वाग्दोर्मेध्राङ्घ्रिवायवः यदैते सङ्गतो भावा भूतेन्द्रियमनोगुणाः यदा यदननिर्माणो न सेकुर्ब्रह्मवित्तमम् तदा संहत्य चान्योन्यं भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय शोभयं सकृजुर्यतः वर्षभूकसहस्रान्ते तडन्दमुदकेशयं कालकर्मस्वभावस्थो जीवो जीवमजीवयतो स एव पुरुषस्तस्मादण्डं निर्भित्य निर्गतः सहस्रोर्वङ्घ्रियाः बाह्वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः काद्यादिभिरतः शब्दोर्ध्वं जगदादिभिः पुरुषस्य मुखं ब्रह्म क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा महर्लोको महात्मनः ग्रीवायां जनलोकश्च तपोलोकस्तनद्वयात् मूर्धभिः सत्यलोकस्तु ब्रह्मलोकसनातनः तत्कत्यां चातलं क्लुप्रुतं उरुभ्यां वितलं विभोः जानुभ्यां सुतलं शुद्धं जङ्घाभ्यां तु तलातलं महातलं तु गुल्पाभ्यां प्रपताभ्यां रसातलं पातालं पादतलत इति लोकमयः पुमान् भूर्लोककल्पितपद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोककल्पितो मूर्ध्ना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पञ्चमोऽध्यायः। श्रीहर्ये नमः। श्रीहर्ये नमः। श्रीहर्ये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।